लक्ष्मीनारायणाभ्यो नमः सीतारामाभ्यो नमः अरुंधति वशिष्ठाभ्यो नमः सीतारामाभ्यो नमः उमाकाशे विश्वेश्वराभ्यो नमः गोविंदाय नमः మైక్ లోకి వెళ్ళిపోతాం మైక్ లోకి మీరు దిగి స్టార్ట్ అయినప్పుడు మాట్లాడద్దని हरे श्री कृष्णाय नमः श्री कृष्णाय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः पुरुषोत्तमाय नमः जनार्दनाय नमः ओम स्वाहा ओम महा ओम जनः ओम तमः ओम तत्सर्ववर्णे मर्गोरेष्टिदेः दियो यो प्रचोदयातं मापो जलसमृतं ब्रह्मपूर्वावश्रवः चेदिस ममानुपुण्डे मम बलवदक्षाय द्वारा श्री परमेश्वर विद्यतं महाश्याः आदि ब्रह्मणः द्वितीयः श्री श्रवकर्मश्रेयः दक्षिणानेनः भाद्रपदमासस्यामेः स्वपदवसीमा सदावप्रश्याः